नमस्कार राहुल महोदय, श्रूयते वा? हेलो, महोदय, होस्ट डिसेबल्ड पार्टिसिपेंट स्क्रीन शेयरिंग इति आगच्छति। हाँ, क्षण पश्यामि। आम् इदानीं प्रयतताम्। कृतवती महोदय, एतावत् न प्राप्तं। हा अस्तु, समीचीनम्। इदानीं भवती तद् क्रोम् दर्शयतु, भवत्याः ब्रौसर् दर्शयतु। आम्, संस्कृतजालक्षेत्रं कम्प्यूटर् सेटप् इति अस्ति खलु, तत् तत्र गच्छतु। किं महोदय? एकं टेब् अस्ति खलु, संस्कृतजालक्षेत्रं कम्प्यूटर् सेटप् इति, तत्र गच्छतु। एतद्वा? प्रतीक्षिताम्। हा अधः गच्छतु। हा तिष्ठतु तिष्ठतु, उपरि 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 किञ्चित् उपरि। हा तिष्ठतु तिष्ठतु तिष्ठतु। इदानीं गिट् क्लोन् कण्टेण्ट् इति इत्यादिकमस्ति। आं तथैव तत्र अधः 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 अधः। हा अधः तदेव, पूर्णपङ्क्तिम् अनुकृत्य एकां पङ्क्तिं गृहीत्वा तत्र स्थापयतु, एकामेव पङ्क्तिं, न तु पङ्क्तिद्वयम्। एतत् पूर्णं वा? पूर्णं। इदानीं तत्र टर्मिनल् मध्ये स्थापयतु, कमेण्ट् प्रॉम्प्ट् मध्ये। भवत्याः दर्शकयन्त्रं सम्यक् कार्यं करोति वा? किं यन्त्रं महोदय? 24 inches एकं क्रीतवती खलु, तत् सम्यक् कार्यं करोति महोदय। चिन्ता नास्ति, चिन्ता नास्ति, करोति। तर्हि तस्य प्रयोगं करोति खलु भवती? किं गतचक्रे न कृतवती, उपसर्गार्थचन्द्रिकायाः कृते न कृतवती, किञ्चित् दिनानि एव कृतवती तत्र। सौकर्यं नानुभूयते वा तस्य प्रयोगे? आम्, किन्तु अहं लेप्टाप् मध्ये एव कृत्वा अभ्यासः जातः मम। इतोपि आनुकूल्यं भवेत् विशिष्य अस्मिन् कार्ये, यतोहि सूक्ष्मतया द्रष्टव्यं भवति। हा हा, तथा वा? पश्यतु, प्रयततां, तत्र आनुकूल्यं भवेत् इति मम संशयः। एवं वा? न, प्रथमं यदा भवान् उक्तवान् आसीत् तदा तत्रैव कृतवती आसम्, तत्र बहु सम्यक् जायमानमासीत्। किन्तु अनन्तरं एवं कार्यं किमर्थं काठिन्यम् अनुभवति खलु? सत्यं, करोमि महोदय। इदानीं सर्वं लब्धम्, एटम् इति उद्घाटयतु। समीचीनं, क्षणम्। अस्तु, इदानीम् एतत् सर्वं पिदधातु इति किञ्चित् उद्घाटितम्। एतद् क्लोस् करोमि वा? न, तद् न, अधः आने तत्र सञ्चिकाः उद्घाटिताः सन्ति खलु, 104, 105 इत्यादिकं। न, तद् न, तद् न, आटम् मध्ये एव गच्छतु। आटम् मध्ये सञ्चिकाः उद्घाटिताः, v2.txt, v3.txt, उपरि दक्षिणपार्श्वे उपरि नयतु, सूचीम् उपरि नयतु।
इतोपि उपरि नयतु सूचीं, सूचीम् उपरि नयतु, स्क्रोल् न करोतु, सूचीम् उपरि नयतु. एतद् वा? इतोपि उपरि, मास्तु मास्तु मास्तु, न न न इतोपि उपरि नयतु, उपरि नयतु, स्क्रोल् न करोतु, उपरि नयतु. एतद् वा? हेल्प् समीपे नयतु सूचीं. हेल्प् यदि दृश्यते उपरि तस्य अधः वि टु डाट् टि एक्स् टि इति अस्ति, तस्य उपरि नयतु. एतद् इदानीं रैट् क्लिक् करोतु, क्लोज् आल् टाब्स् इति करोतु. तावत्यः सञ्चिकाः उद्घाटिताः अत्र, इदानीं सर्वार्गताः भवति. इदानीं सान्स्क्रिट् कण्टेण्ट् इति अस्ति खलु, तद् पिदधातु, तत् कोलाप्स् करोतु उपरि मम पार्श्वे. अत्रैव अत्रैव आटम् मध्ये एव, अन्यत्र न, आटम् मध्ये मम पार्श्वे सान्स्क्रिट् कण्टेण्ट् इति अस्ति खलु, तत् कोलाप्स् करोतु. एतद् कोलाप्स् करोतु. वेदा यजुः कण्टेण्ट् इति नूतनतया आगतं, तद् उद्घाटयन्ति. तत्र तैत्तिरीयम् इत्यत्र गच्छतु, न न तैत्तिरीयं न, तद् पुनः कोलाप्स् करोतु. वाचीयम् इत्यत्र गच्छतु. एतद् माध्यन्दिनं शतपथब्राह्मणं, तदनन्तरं वेबर् स्रोतः सस्वरम्. इदानीं ट्वेल् द्वादश वन् वन् डाट् एम् डि इति उद्घाटयतु. अस्तु, इदानीम् एषः पाठः परिष्करणीयः. इदानीं किं दृष्ट्वा परिष्करोति इति सङ्केतं प्रेषयामि, क्षणं. प्रेषितं वा न वा, तथा द्वितीयोपि कश्चन इदानीं सङ्केतः प्रेषितः, तदपि पश्यतु. हा, तस्य उपरि क्लिक् करोतु. एतस्य उपरि वा क्लिक् करोतु. अस्तु, इदानीं शतपथब्राह्मणस्य द्वौ पाठौ स्तः. एकः वंशीधरशास्त्रिपाठः यदि इदानीं भवती उद्घाटयति, परः वेबर् महाशयस्य पाठः यत् पूर्वम् उद्घाटितवती वा. इदानीं करणीयं भवत्या तत्र आटम् इत्यत्र गच्छतु. अस्तु, प्रथमम् एतद् 12 इति अस्ति खलु, तस्मिन् स्वराः सम्यक् यथा स्युः तथा कल्पनीयम्. इदानीं तत्र वेबर् पाठे 12.1.1 इत्यत्र गच्छतु, अत्र उपरि वामपार्श्वे 12.1.1 इति यथा दृश्येत तथा गच्छतु. अग्रे स्क्राल् करोतु, अधः स्क्राल् करोतु, स्क्राल् करोतु, पेज् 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 परिवर्तयतु. पेज् नम्बर् 26 मध्ये अस्ति, न तथा न, तदैकैकपृष्ठमेव अग्रे गच्छति. तथा न तथा न तथा न, इतोपि मध्ये मध्ये आनयतु सूचीं, सूचीं मध्ये आनयतु वामपार्श्वे. तत्रैव इतोपि तदग्रे आकर्षतु, अग्रे बहु आकर्षतु, बहु आकर्षतु,
चतुर्दश अध्यायाः सन्ति, द्वादश अध्याये गन्तव्यम्। इतोपि इतोपि त्यजतु इदानीं, तत्रैव त्यजतु, पश्यामः कुत्र गतम्। ओहो इदानीमपि पञ्चमे अध्याये, तत् कथम्? ओहोहो अस्तु, इतोपि किञ्चित् अग्रे गच्छतु, पश्यामः। त्यजतु अस्तु, क्षणं तिष्ठतु। इदानीं पश्यतु, स्वरचिह्नानि, स्वरचिह्ने द्वे स्तः वेबर् पाठे, स्तः अधः एका रेखा, अधः द्वे रेखे खलु, ज्ञो इत्यस्य अधः द्वे रेखे, वै इत्यस्य अधः एका रेखा, प इत्यस्य एका रेखा। आटं मध्ये गच्छतु। इदानीं पश्यतु, अत्र यम् इत्यस्य अधः अपि स्वरो अस्ति, परन्तु आदर्शग्रन्थे तद् नास्ति, अतः तद् निष्कासनीयम् इतः। ओके, निष्कासयतु, डिलीट् करोतु। समीचीनं, एतादृशम् अधिकस्वराः अस्मिन् विद्यन्ते प्रायेण, अथवा केचन दोषाः स्युः, तद् वेबर् ग्रन्थं दृष्ट्वा समीचीनम्। ओके, तर्हि एतद् दृष्ट्वा करणीयं वा? हा, एतद् दृष्ट्वा करणीयं, सत्यं, स ए कार्यस्य। एवम् एषः कार्यस्य एकः भागः, अपरः भागः इदानीम् उच्यते। इदानीं आटमध्ये प्रति गच्छतु। इदानीं किं करोतु भवती, उपरि गच्छतु, वामपार्श्वे उपरि, वामपार्श्वे उपरि तिष्ठतु, तिष्ठतु। इदानीं वेबर् स्रोतः इति दृष्टः, तदस्ति, तदनन्तरं वंशपाठः इति अस्ति, उद्घाटयतु, तदुद्घाटयतु, स्वरम् इत्यत्र गच्छतु, द्वादशाध्यायं प्रति गच्छतु, द्वादशतम, ओ अत्र समीचीनं, प्रथम प्रथमं प्रथमां सञ्चिकाम् उद्घाटयतु, उद्घाटयतु, उद्घाटयतु। अत्र पश्यतु, अत्र वंशीधरपाठस्य वंशीधरपाठः अत्र आनीतव्यः अन्ततो गत्वा, तदपि एतत् परिष्करणीयम्, एतद् प्रायेण पश्चात् परिष्करिष्यामः, आदौ एतद् द्वादशकाण्डस्य वेबर् पाठस्य शोधनं भवती साधयतु आदौ। तत्र किं भवति, कदाचित् एते वेबर् मूलग्रन्थे केचन टङ्कणदोषाः, मुद्रणदोषाः आसन्, तत् समीकृताः। एतद् वेबर् पुनः वेबर् सञ्चिकां प्रति गच्छतु, अत्रैव उपरि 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 उपरि, अत्र न आटं मध्ये, एतद् वंशीधरस्य पाठं अपि दधातु, अत्र उपरि वन् डाट् एम् डि इति अस्ति खलु, तत्र सूचीं नयतु, उपरि वन् डाट् एम् डि इति अस्ति, उपरि उपरि हेल्प् समीपे, दक्षिणपार्श्वे यद् उद्घाटितमस्ति, दक्षिणपार्श्वे आकर्षतु, इतोपि दक्षिणपार्श्वे, एतत् पिदधातु। इदानीम् एतत् यदस्ति अत्र पश्यतु, अत्र प्रायेण एषः तत्र मूले यो यः पाठो अस्ति तस्मात् वरीयान् एषः पाठः एकया दृष्ट्या, नाम तत्र दोषाः केचन स्युः अत्र समीकृताः वर्तन्ते, परन्तु अपर दोषो अस्ति, अधिकस्वराः प्रायेण सन्ति, अथवा कुत्रचित् स्वराः लुप्ताः स्युः, अथवा अन्यथा कृताः, तद् परिवर्तनीयम्, एकः विचारः। अस्तु, तत्र द्वेधा स्वरौ स्तः खलु, ज्यो इत्यस्मादः एकविधस्वरः अस्ति, अपि च वै इत्यस्मादः एकः स्वरौ अस्ति, तत्र
तत्र गौ अपि यथास्थानं भवती स्थापयितुं प्रयतताम् कापि पेस्ट् करणीयं तावदेव द्वौ एकं वा अन्यद् वा कापि पेस्ट् करणीयम् एवं वा इदानीम् एकं कापि पेस्ट् कृत्वा पश्यामि वा महोदय पश्यतु एतद् बृहद्यन्त्रमस्ति खलु इदानीं दर्शकयन्त्रमस्ति भवत्या सकाशे भवती तत्र उद्घाटयतु अपि च लेप्टाप् मध्ये अपि द्रष्टुं शक्नोति खलु लेप्टाप् मध्ये आटं चालयतु एवं दृष्ट्वा तत्र समीकर्तुं शक्नोति ओके तथा वा एव उत्तमं महोदय किन्तु एवम् आगच्छति खलु समीचीनं समीचीनम् एतत्तु अन्यद् अक्षरं विना एवं दृश्यते अन्येन अक्षरेण स्थापयति तदा अन्यथा दृश्यते यथा अत्र दृश्यते ओ तथा वा स्थापयित्वा द्रष्टुं शक्नोति अत्र यो इति अस्ति तस्य अधः स्थापयतु तस्य पार्श्वे पेस्ट् करोतु तावदेव अन्यत् किमपि नास्ति स्पष्टम् अस्तु महोदय स्पष्टं महोदय इदानीं कथम् एतद् रक्षयित्वा प्रेषणीयम् इति पश्यामः तद् प्रायणं प्रतिदिनं यथा प्रसारणम् आकर्षतु आकृष्ट भवती आकर्षं जानाति खलु तद् गिट् बैश् मध्ये चालनीयं खलु गिट् बैश् मध्ये कथं चलति दर्शयतु एकवारम् अत्र खलु अत्र वा सिपि वेदाः यजुः कण्टेण्ट् इत्यत्र गच्छतु तस्मिन् गत्वा तदनन्तरं चालयतु एवं कुत्र गन्तव्यं महोदय तत्रैव तत्रैव गच्छतु बाष् सिडि स्पेस् टैप् करोतु VED इति टैप् कृत्वा टाब् नुदतु एण्टर् करोतु समीचीनम् अत्र चालयतु गिट् स्ट्रीम् मास्टर् इत्यादिकं यथासाधारणं चालयितुं शक्नोति एवं वा किं महोदय भवती कमेण्ट् जानाति खलु यथासाधारणं तत्र एतद् अत्रैव चालयति स्पष्टं खलु तद् इदानीं पुष् कृत्वा दर्शयतु पुष् कृत्वा कथं प्रेषणीयमिति पश्यतु आटं द्वारा एतत् खलु तत्र यो इत्यस्मिन् स्वरं स्थापितवती तद् निष्कासयतु आदौ समीचीनं सेव् करोतु समीचीनम् इदानीं स्टेज् आल् स्टेज् आल् तदनन्तरं कमिट् करोतु तदनन्तरं पुष् करोतु कदाचित् भवत्याः सन्देहो भवति चेत् प्रकाशितग्रन्थे पाठः समीचीनो वा अत्र उट्टङ्कितः पाठः समीचीनो वा इति प्रश्नः भवति चेत् भवती टेलिग्राम् द्वारा प्रष्टुमर्हति अस्तु महोदय प्रायेण उत्तरे विलम्बः स्यात् यतोहि अहं नगरे न भवामि तथापि उत्तरं दास्यामि अस्तु वा अस्तु महोदय अस्तु पुष् कृतवती पुल् रिक्वेस्ट् इति दर्शयतु कथं करणीयं महोदय इदानीं कान्ट्रिब्यूट् इति करोतु एतत् जानाति भवती ओपन् पुल् रिक्वेस्ट् तावदेव
create pull request. समीचीनं समीचीनं. तर्हि एतावदेव कार्यं प्रायेण. एतद् द्वादश काण्डस्य एव अत्र समीकरणम् अपेक्षितं पेपर् पाठे. तदनन्तरं तत् तद् समाप्तं चेत् अग्रे पश्यामः वंशीधरपाठे कथं संस्करणीयम् इति. अस्तु वा? अस्तु महोदय. इदानीं मया वेबर् स्रोतः इति यदस्ति तत्र करणीयं. तत्र करणीयं. अस्तु महोदय. नमस्कारः. धन्यवादाः महोदय. नमस्ते.